संस्कृत भाषा शिक्षण में आपका हार्दिक स्वागत है। पूर्व भाग में हमने अस् धातु के भूतकाल रूपों का अभ्यास किया है। इस भाग में उसका और थोड़ा अभ्यास करके फिर आगे बढ़ेंगे। नमो नमः। संस्कृत भाषा शिक्षणे भवतां सर्वेषां स्वागतम्। इदानीं वयं पूर्वतनपाठस्य पुनस्मारणं कुर्मः। आसीत् एकवचनम्, आसन् बहुवचनम्। अहम् एकवचने वदामि, भवन्तः बहुवचने परिवर्तनं कुर्वन्तु। बालकः विद्यालये आसीत्। बालकाः विद्यालये आसन्। कर्मकरः वाटिकायाम् आसीत्। कर्मकराः वाटिकायाम् आसन्। गृहिणी मन्दिरे आसीत्। गृहिण्यः मन्दिरे आसन्। गृहिण्यः मन्दिरे आसन्। गृहिण्यः मन्दिरे आसन्। बालिका क्रीडाङ्गणे आसीत्। बालिकाः क्रीडाङ्गणे आसन्। महिला गृहे आसीत्। महिलाः गृहे आसन्। फलं वृक्षे आसीत्। फलानि वृक्षे आसन्। मीनः नद्याम् आसीत्। मीनाः नद्याम् आसन्। कर्मकरी मार्गे आसीत्। कर्मकर्यः मार्गे आसन्। कर्मकर्यः मार्गे आसन्। कर्मकर्यः मार्गे आसन्। उत्तमम्। एवमेव आसम् आस्म, आसम् एकवचनम्, आस्म बहुवचनम्। पुनः एकवचने अहं वदामि, बहुवचने परिवर्तनं कुर्वन्तु। अहं गृहे आसम्। वयं गृहे आस्म। अहं नगरे आसम्। वयं नगरे आस्म। अहं मन्दिरे आसम्। वयं मन्दिरे आस्म। अहं चित्रमन्दिरे आसम्। वयं चित्रमन्दिरे आस्म। अहं मार्गे आसम्। वयं मार्गे आस्म। अहं क्रीडाङ्गणे आसम्। वयं क्रीडाङ्गणे आस्म। अहं शालायाम् आसम्। वयं शालायाम् आस्म। अहं नगर्याम् आसम्। वयं नगर्याम् आस्म। सुधाखण्डः। अहं सुधाखण्डेन लिखामि। दन्तकूर्चः। दन्तकूर्चेण दन्तधावनं कुर्मः। दण्डः। दण्डेन अहं न ताडयामि। चषकः। जलं पिबतु। चषकेण जलं पिबति। शर्करां खादतु। चमसेन शर्करां खादति। हस्तः। हस्तेन स्पर्शं करोमि। चषकः चषकेण, चमसः चमसेन, हस्तः हस्तेन, सुधाखण्डः। सुधाखण्डेन। दण्डः दण्डेन। दन्तकूर्चः दन्तकूर्चेन। अब आप समझ ही गए होंगे कि यहाँ तृतीया विभक्ति का प्रयोग किया गया है। जैसे हस्तेन स्पर्शं करोमि, चमसेन शर्करां खादति। इन वाक्यों में हस्तः, मुखम आदि साधन है, इसीलिए उनकी तृतीया विभक्ति है। काम करने में जो साधन बनता है उसकी तृतीया विभक्ति होती है। हस्त, चमस, सुधाखंड, दंड आदि अकारांत पुल्लिंग शब्द हैं। इनके तृतीया विभक्ति में हस्तेन, चमसेन, सुधाखंडेन, दंडेन ऐसे रूप बनते हैं। कंकतम्। अहं कंकतेन केशप्रसादनं करोमि। करवस्त्रम्। करवस्त्रेण मार्जनं करोमि। कन्दुकम्। बालाः कन्दुकेन क्रीडन्ति। उपनेत्रम्। उपनेत्रम्। उपनेत्रेण पश्यामि। कन्दुकं कन्दुकेन। पुस्तकं पुस्तकेन। उपनेत्रं उपनेत्रेण। ये सब अकारांत नपुंसकलिंग शब्द हैं। इनके तृतीया विभक्ति में कंकतेन, पुस्तकेन, मस्तकेन ऐसे रूप होंगे। छुरिका। अहं छुरिकया फलं कर्तयामि। मापिका। वयं मापिकया मापनं कुर्मः। कुञ्चिका। तालः। अहं कुञ्चिकया तालम् उद्घाटयामि। माला। मालया अलङ्कारं कुर्मः। कुञ्चिका कुञ्चिकया। माला मालया। मापिका मापिकया। पत्रिका पत्रिकया। ये सब आकारांत स्त्रीलिंग शब्द हैं। इनके तृतीया विभक्ति में मापिकया, संचिकया, मालया ऐसे रूप होंगे। कर्तरी। अहं कर्तर्या कर्तयामि। अंकनी। अंकन्या चित्रं लिखामः। दर्वी। दर्व्या परिवेषणं करोति। लेखनी। लेखन्या लिखामः। मार्जनी। मार्जन्या मार्जयामः। द्रोणी। द्रोण्या जलं नयामः। कर्तरी कर्तर्या। अंकनी अंकन्या। लेखनी लेखन्या। घटी घट्या। मार्जनी मार्जन्या। दर्वी द्रोणी द्रोण्या। ये सब ईकारांत स्त्रीलिंग शब्द है। इनके तृतीया विभक्ति में लेखन्या, अंकन्या, द्रोण्या ऐसे रूप होंगे। अहं पत्रं दर्शयामि। कृष्णः कृष्णेन, रामः रामेण, गोविन्दः गोविन्देन। भवन्तः दृष्ट्वा वदन्तु। कृष्णः कृष्णेन, लेखकः लेखकेन, चषकः चषकेन, पाठः पाठेन, कलशः कलशेन, दन्तकूचः दन्तकूचेन, चमसः चमसेन, स्यूतः स्यूतेन, फलं फलेन, फलं फलेन, फलं फलेन, मस्तकं मस्तकेन, रमा रमया, रमा रमया, रमा रमया, राधा राधया, सीता सीतया, मापिका मापिकया, पत्रिका पत्रिकया, संचिका संचिकया, माला मालया, छुरिका छुरिकया, छुरिका छुरिकया, छुरिका छुरिकया, पार्वती पार्वत्या, रमा रमया, राधा राधया, सीता सीतया, मापिका मापिकया, पत्रिका पत्रिकया, पेटिका पेटिकया, संचिका संचिकया, माला मालया, भगिनी भगिन्या, द्रोणी द्रोण्या, अंकनी अंकन्या, लेखनी लेखन्या, घटी घट्या, कूपी कूप्या। इदानीं वयम् एतेषां शब्दानाम् उपयोगं कृत्वा वाक्यं रचयामः। भवान् वदतु। सः लेखन्या लिखति। उत्तमम्। अहं चमसेन शर्करां खादामि। सः दन्तकूर्चेन दन्तधावनं करोति। सा कन्दुकेन क्रीडति। अहं दण्डेन न ताडयामि। उत्तमम्। सीता उपनेत्रेण पश्यति। अहं हस्तेन कार्यं करोमि। उत्तमम्। शिक्षिका मार्जन्या मार्जयति। अहं चषकेन जलं पिबामि। अर्चकः मालया देवम् अलङ्करोति। वयं सुधाखण्डेन लिखामः। एषा लेखन्या पत्रं लिखति। जनाः घट्या समयं जानन्ति। उत्तमम्। अहं लोकयानेन नगरं गच्छामि। बालिका द्विचक्रिकया विद्यालयं गच्छति। जनाः त्रिचक्रिकया सञ्चारं कुर्वन्ति। सचिवाः विमानेन विदेशं गच्छन्ति। बालकः नौकया गच्छति। लोकयानं लोकयानेन, द्विचक्रिका द्विचक्रिकया, त्रिचक्रिका त्रिचक्रिकया, विमानं विमानेन, नौका नौकया। इदानीं भवन्तः कथं गच्छन्ति वदतु। अहं लोकयानेन गच्छामि। उत्तमं। भवती वदतु। अहं लोकयानेन विद्यालयं गच्छामि। समीचीनं। भवान् किं करोति? अहं त्रिचक्रया गच्छामि। त्रिचक्रिकया गच्छामि। त्रिचक्रिकया गच्छामि। भवान्? अहं द्विचक्रिकया क्रीडाङ्गणं गच्छामि। उत्तमं। भवती? अहं विमानेन दिल्लीनगरं गच्छामि। उत्तमम्। अहं नौकया देशान्तरं गच्छामि। उत्तमम्। अहं द्विचक्रयानेन शालां गच्छामि। द्विचक्रिकया। अहं द्विचक्रिकया शालां गच्छामि। अब आप समझ गए होंगे कि जब हम किसी वाहन से प्रयाण करेंगे तो उसे बताने के लिए तृतीया विभक्ति का प्रयोग करेंगे। इदानीं वयम् अन्यमेकम् अभ्यासं कुर्मः। कूर्चः। कूर्चेण अहं चित्राणि लिखामि। कूर्चः कूर्चेण। वदन्ति वा इदानीं? कूर्चः। कूर्चेण अहं चित्राणि लिखामि। कुञ्चिका। कुञ्चिकया अहं तालम् उद्घाटयामि। उट्टङ्कनयन्त्रम्। उट्टङ्कनयन्त्रेण अहम् उट्टङ्कनं करोमि। कर्तरी। कर्तर्या अहं कागदं कर्तयामि। विमानम्। विमानेन अहं सञ्चारं करोमि। स्यूतः। स्यूतेन अहं वस्तूनि आनयामि। लेखनी। लेखन्या अहम् अक्षराणि लिखामि। द्विचक्रिका। द्विचक्रिकया अहं विद्यालयं गच्छामि। लोकयानम्। लोकयानेन अहं प्रयाणं करोमि। दण्डः। दण्डेन अहं शुनकं ताडयामि। तुला। तुलया अहं वस्तूनि तोलयामि। दूरवाणी। दूरवाण्या अहं सम्भाषणं करोमि। अहं शब्दद्वयं वदामि, भवन्तः वाक्यं रचयन्तु। व्याधः बाणः। भवान् वदतु। व्याधः बाणेन व्याघ्रं मारयति। शिक्षकः सुधाखण्डः। शिक्षकः सुधाखण्डेन लिखति। लोहकारः मुद्गरः। लोहकारः मुद्गरेण ताडयति। अर्चकः माला। अर्चकः मालया देवम् अलङ्करोति। सुरेशः कुञ्चिका। सुरेशः कुञ्चिकया तालम् उद्घाटयति। उत्तमम्। जनाः वाहनं। जनाः वाहनेन सञ्चरन्ति। सौचिकः कर्तरी। सौचिकः कर्तर्या कागदं कर्तयति। माता वेलनी। माता वेलन्या रोटिकां करोति। सैनिकः गदा। सैनिकः गदया शत्रुं मारयति। पिता स्यूतः। पिता स्यूतेन वस्तूनि आनयति। उत्तमम्। वर्णकारः कूर्चः। वर्णकारः कूर्चेन चित्रं लिखति। सर्वे जिह्वा। सर्वे जिह्वया रुचिम् आस्वादयन्ति। समीचीनम्। अब आप एक दृश्य देखेंगे जिसके संभाषण में तृतीया विभक्ति के रूपों का ज्यादा प्रयोग किया गया है। वरलक्ष्मी, वरलक्ष्मी। ओ अहो इन्दिराक्षी, आगच्छतु, उपविशतु। सर्वं कुशलं किम्? सर्वं कुशलं। किं करोति भवती? अहं पाकं करोमि। कः विशेषः? अद्य बान्धवाः आगच्छन्ति, अतः विशेषः पाकः। एवं वा? भवती किं किं करोति? अहम् आलुकेन व्यञ्जनं करोमि, कूष्माण्डेन क्वथितं करोमि। बहु मरीचिकाः सन्ति खलु? मरीचिकया किं करोति भवती? एषा महामरीचिका, एषा कटुः नास्ति। एतया भर्जं करोमि। भवती रोटिकां न करोति वा? करोमि। रोटिकया सह दालमपि करोमि। किमपि मधुरं करोमि? पायसं करोमि। पायसं वा? घृतेन पायसस्य रुचिः अधिका भवति। इदानीं वदतु, अहं किं साहाय्यं करोमि? साहाय्यं किमपि मास्तु भोः, मया सह सम्भाषणं करोतु, पर्याप्तं। तर्हि भवती एव सर्वं करोतु, अहं सर्वेषां रुचिं पश्यामि। इदानीं वयम् एकं सुभाषितं शृणुमः। अकृत्वा परसन्तापम् अगत्वा खलनम्रता अकृत्वा परसन्तापम् अगत्वा खलनम्रता अनुत्सृज्य सतां वर्त्म यत् स्वल्पमपि तद्बहु। यत् स्वल्पमपि तद्बहु। अकृत्वा परसन्तापम् अगत्वा खलनम्रता अनुसृज्य सतां वर्त्म यत् स्वल्पमपि तद्बहु। यत् स्वल्पमपि तद्बहु। यत् स्वल्पमपि तद्बहु। इदानीं यत् सुभाषितं श्रुतवन्तः तस्य सुभाषितस्य अर्थः एवमस्ति। जीवने सज्जनैः कथं व्यवहर्तव्यम् इति एतस्मिन् सुभाषिते उक्तमस्ति। यदि एतत् सर्वमपि अकृत्वा जीवने अत्यधिकं सम्पादयति चेदपि तस्य मूल्यमेव न भवति। इस सुभाषित का अर्थ यह है कि दूसरों को कष्ट दिए बिना, दुष्टों के आगे अपने आप को झुकाए बिना और महापुरुषों के बताए गए मार्ग का परित्याग किए बिना यदि कम ही अर्जित हो तो वह भी बहुत है। अहम् इदानीम् एकां कथां वदामि, भवन्तः सर्वे सावधानेन शृण्वन्तु। पूर्वं कलिङ्गदेशम् अशोकमहाराजः पालयति स्म। एकदा सः मन्त्रिणा सह विहारार्थं बहिर्गतवान् आसीत्। तत्र मार्गे कञ्चित् बौद्धभिक्षुं सः दृष्टवान्। सः भिक्षोः समीपं गतवान्, भक्त्या तस्य पादारविन्दयोः शिरः स्थापयित्वा नमस्कारं कृतवान्। भिक्षुः आशीर्वादं कृतवान्। परन्तु एतत् सर्वमपि तस्य मन्त्री आश्चर्येण पश्यन् आसीत्। एतद् तस्मै न अरोचत। सः महाराजं पृष्टवान्, भोः महाराजा, भवान् एतस्य राज्यस्य चक्रवर्ती अस्ति, भवान् किमर्थं तस्य पादारविन्दयोः शिरः स्थापितवान् इति। तदा महाराजः किमपि न उक्तवान्, मौनं हसितवान्। कानिचन दिनानि अतीतानि। एकदा अशोकः मन्त्रिणम् उक्तवान्, भोः मन्त्रिन्, भवान् इदानीमेव गत्वा एकस्य अजस्य, एकस्य व्याघ्रस्य, एकस्य मनुष्यस्य शिरः आनयतु। तदा मन्त्री अरण्यं गतवान्, एकस्य व्याघ्रस्य शिरः आनीतवान्, मांसापणं गतवान्, तत्र एकस्य अजस्य शिरः आनीतवान्, तथा एव श्मशानं गतवान्, तत्र एकः मनुष्यः मृतः आसीत्, तस्य शिरः अपि आनीतवान्, महाराजाय दत्तवान्। महाराजः उक्तवान्, भोः, एतत् सर्वमपि भवान् नीत्वा विक्रीय आगच्छतु। मन्त्री विपणिं गतवान्, तत्र कश्चन मांसभक्षकः अजस्य शिरः क्रीतवान्, अन्यः कश्चन अलङ्कारप्रियः व्याघ्रस्य शिरः क्रीतवान्, परन्तु मनुष्यस्य शिरः कोऽपि न क्रीतवान्। अनन्तरं मन्त्री निराशया महाराजस्य समीपम् आगत्य निवेदितवान्। महाराजः उक्तवान्, भवतु, भवान् एतद् शिरः दानरूपेण ददातु इति। पुनः मन्त्री विपणिं गतवान्, तत्र सर्वान् उक्तवान्, भोः एतद् शिरः दानरूपेण ददामि, स्वीकुर्वन्तु स्वीकुर्वन्तु इति। परन्तु कोऽपि न स्वीकृतवान्। मन्त्री आगत्य महाराजं सर्वं निवेदितवान्। महाराजः उक्तवान्, इदानीं ज्ञातवान् खलु, यावत् जीवामः तावदेव मनुष्यस्य शरीरस्य महत्त्वं भवति। जीवाभावे मनुष्यशरीरं व्यर्थं भवति, तदा शिरसः अपि महत्त्वं न भवति। अतः जीवितकाले एव वयं यदि सज्जनानां श्रेष्ठानां पादारविन्दयोः शिरः संस्थाप्य आशीर्वादं स्वीकुर्मः तर्हि जीवनं सार्थकं भवति। एतत् श्रुत्वा मन्त्री समाहितः अभवत्। कथायाः अर्थं ज्ञातवन्तः खलु? आम्, ज्ञातवन्तः। धन्यवादः। नमो नमः। नमो नमः। Mm-hmm.